श्रीसुब्रह्मण्यभुजङ्गम् सदा बालरूपापि विघ्नात्रिहन्त्री महादन्तिवक्त्रापि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्ता श्रियं कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्या हृदे द्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चेत्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा सन्निधानं गतामानवामि भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाब्धेस्तरङ्गालयं यान्ति तुङ्गं तथैवापदसन्निधौ सेवतां मे इति वोर्मिपङ्क्तिं नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहन्तम् गिरौ मन्निवासे नरायेधिरूढा सदा पर्वते राजते तेधिरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढ सदेवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहन्तं लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसंच्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणध्वंसके मञ्जुलेत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमाना पणत्किङ्किणीमेखला शोभमाना लसद्धेमपट्टेन वेद्योतमाना कटिं भावये स्कन्दते दीप्यमाना पुलिन्देशकन्याघना भोगतुङ्ग स्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहं तारकारे तवोर स्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृताण्ड निरस्ते भशुण्डान् विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणशौण्ड सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदा षण्मृगाङ्कायदिस्यु समुद्यन्त एव स्थिताश्चेत् समन्तात् सदा पूर्णबिम्बाकळङ्कैश्च हीना सदा त्वन्मुखाना ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासै सहंसानि चञ्च कटाक्षावली भृङ्गसङ्घो
सुधास्यन्ति बिम्बाधराणि ससूनु तवालोकयेषन्मुखाम्भोरुहाणि विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन्दिषु द्वादशस्वीक्षणेषु मयेषत्कटाक्षसकृत्पातितश्चेत् भवेत्ते दयाशीलकानामहानिः सुताङ्गोद्भवो मेऽसि जीवेति षट्धा जपन्मन्त्रमीशो मुदा जेघतेयान् जगद्भारभृद्भ्यो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिराम चलत्कुण्डलश्रीलसद्गण्डभागः कटौ पीतवासाकरे चारुसिक्ति पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वत्सेति हस्त्रान् प्रसार्य वयत्यादराच्छङ्करे मातुरं कात् समुत्पद्यतातं श्रयन्तं कुमारं हराश्लेष्टगात्रं भजे बालमूर्तिम् कुमारे ससूनो गुहस्कन्दसेनापते शक्तिपाणे मयूराधिरूढ पुलिन्दान्पजाकान्तभक्तातिहारिन् प्रभोतारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रियेणष्टसन्ध्ये विचेष्टे कफोत्कारिवक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं द्रुतं मे दयालो भवाग्रे गुहत्वम् कृतान्तस्य दोतेषु चण्डेषु कोपादहच्छेन्धिभिन्धेति मान्तचयत्सु मयूरं समारोह्य माभैरिति त्वं पुरशक्तिपाणेर्ममायाहि शीघ्रम् प्रणम्यासकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम् न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा सहस्राण्डभोक्ता त्वया शूरनाम हतस्तारकः सिंहवक्त्रस्य दैत्यः ममान्तःहृदिस्थं मनः क्लेशमेकं नाहंसि प्रभो किं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे भवद्भक्तिरोधं सदा क्लप्तबाधं ममाधिन्द्रुतं नाशयो मासु तत्त्वम् अपस्मारकुष्ठक्षयास प्रमेह ज्वरोन्मादगुल्मादिरोगा महान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात्तारकारे द्रवन्ते दृशिस्कन्दमूर्ते श्रुतौ स्कन्दकीर्तेर्मुखे मे पवित्रं सदा तच्चरित्रम् करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तुलीना ममाशेषभावा मुनीनामुताहो नृणां भक्तिभाजमभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वार्थदाने गुहादेवमन्यं न जाने न जाने कलत्रं सुता बन्धुवर्गपशुर्वा
नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्त स्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमार मृगाः पक्षिणोदं शकाये च दुष्टा तथा व्याधयो बाधकाये मदङ्गे भवच्चक्तितीक्ष्णाग्रभिन्ना सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ अहं चातिबालो भवान् लोकतात क्षमस्वापराधं समस्तं महेश नमः केकिनेशक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमं जयापारधामं जयामोघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदाने शसूनो भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं य पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायु लभेत् स्कन्दसायोज्यमन्ते नरः सः इति श्रीपरमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतो श्रीसुब्रह्मण्यभुजङ्गम्। हे स्वामिनाथ करुणाकर दीनबन्धो श्रीपार्वतीश मुखपङ्कज पद्मबन्धो श्रीशादिदेव गणपूजित पादपद्मा वल्लीसनाथ मम देहि करावलम्बम् देवादिदेवनुत देवगणाधिनाथ देवेन्द्रवन्द्य मृदुपङ्कज मञ्जुपाद देवर्षि नारद मुनीन्द्र सुगीत कीर्ते वल्लीसनाथ मम देहि करावलम्बम् नित्यान्नदान निरताखिल रोगहारिम् तस्मात् प्रदान परिपूरित भक्तकामा श्रुत्यागम प्रणववाच्य निजस्वरूपा वल्लीसनाथ मम देहि करावलम्बम् क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूल पाशादिशस्त्र परिमण्डित दिव्यपाणि श्रीकुण्डलीश धृततुण्ड शिखीन्द्रवाह वल्लीसनाथ मम देहि करावलम्बम् देवादिदेव रथमण्डल मध्यवेद्य देवेन्द्रपीठ नगरं दृढचापहस्तम् शूरं निहत्य सुरकोटिभिरीड्यमाना वल्लीसनाथ मम देहि करावलम्बम् हारादिरत्नमणियुक्त किरीटहार केयूरकुण्डल लसत्कवचाभिराम हे वीरतारक जयामर बृन्दवन्द्या वल्लीसनाथ मम देहि करावलम्बम् पञ्चाक्षरादिमनुमन्त्रित गाङ्गतोयै पञ्चामृतैः प्रमुदितेन्द्र मुखैर्मुनीन्द्रैः पट्टाभिषिक्त हरियुक्त परासनाथ
वल्लीसनाथ मम देहि करावलम्बम्। श्रीकार्तिकेय करुणामृत पूर्ण दृष्ट्या कामादिरोग कलुषीकृत दुष्टचित्तम् भक्त्वा तु मामव कलाधर कान्ति कान्त्या वल्लीसनाथ मम देहि करावलम्बम्। सुब्रह्मण्य करावलम्बम् पुण्यं ये पठन्ति द्विजोत्तमः ते सर्वे मुक्तिमयान्ति सुब्रह्मण्य प्रसादतः। सुब्रह्मण्य करावलम्बमिदं प्रातरुत्थाय यः पठे कोटिजन्म कृतं पापं तत्क्षणादेव नश्यति। श्रीस्कन्द उवाच योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारः सेनानी स्वामी शङ्करनन्दनः गाङ्गेयस्ताम्रचूडच्च ब्रह्मचारी सिकिध्वजः तारकारी उमापुत्रः क्रौञ्चारिच्च षडाननः शब्दब्रह्मसमुद्रच्च सिन्धुः सारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मा गुणाधीशः पूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदायकः अष्टाविंशति नामानि मदीयानिति यः पठेत् प्रत्युषं श्रद्धया युक्तो मुक्तो वाचस्पतिर्भवेत्। महामन्त्रमयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा धनार्थी धनमाप्नोति ज्ञानार्थी ज्ञानमाप्नुयात् यद्यदिच्छति तत् सर्वं लभते भक्तिमान् नरः अष्टोत्तरशतावृत्या नियतः परिपूजयेत् सहस्रवारपाठेन मदीयोऽसौ भवेन्नरः। स्कन्द उवाच योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारसेनानीः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारीरुमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धः सारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मा गणाधीश पूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः
अष्टाविंशति नामानि मदीयानीति यः पठेत् प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत्। महामन्त्रमयानीति मम नामानुकीर्तनं महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा। इति श्रीरुद्रयामले प्रज्ञाविवर्धनाख्यं श्रीमत्कार्तिकेयस्तोत्रम्। श्रीसुब्रह्मण्यदण्डकम्। जय वज्रिसुताकान्त जय शङ्करनन्दन जय मारसताकार जय वल्ली मनोहर जय भुजबलनिश्चितानेकविद्याण्डभीकारि सङ्ग्रामकृत्तरकावाप्त गीर्वाणभीड्वान्तमार्ताण्ड षट्वक्त्र गौरीश फालाक्षि सञ्जात तेजः समुद्भूत देवापगापद्मषण्डोत्थितस्वाकृते सूर्यकोटिद्युते भूसुराणाङ्गते शरवण भव कृत्यकास्तन्यपानाप्तषड्वक्त्र पद्मात्रिजाताकराम्भोज संलालनातुष्टकाळी समुत्पन्न वीराग्रसंसेवितानेकबालोचित क्रीडिताकीर्णवारासि शुभृत्वनि संहते देवसेनारते देवतानां पते सुरवरनुतदर्शितात्मेय देव्यस्वरूपामरस्तोम सम्पूज्य कारागृहावाप्तकच्चातस्तुताश्चर्यमहात्मशक्त्यग्रसंभिन्न शैलेन्द्रदैतेय संहार सन्तोषितामात्य संक्लुप्त दिव्याभिषेकोन्नते तोषित श्रीपते सुमशर समदेव राजात्मभूदेव सेनाकरग्राह सम्प्राप्त सम्मोदवल्ली मनोहरी लीला विशेषेन्द्र कोदण्ड भास्वत्कलापोच्य बर्हेन्द्र वाहाधिरूढातिदीनं कृपादृष्टिपातेन मां रक्ष तुभ्यं नमो देव तुभ्यं नमः। इति श्रीसुब्रह्मण्यदण्डकम्। मार्कण्डेय उवाच आग्नेयश्चैव स्कन्दश्च दीप्तकीर्तिरनामयः मयूरकेतो धर्मात्मा भूतेशो महिषार्थनः कामजित्कामदः कान्त सत्यवाग्भुवनेश्वरः शिशुः शीघ्रः शुचिश्चण्डो दीप्तवर्णः शुभाननः अमोघस्त्वनघोरौद्र प्रियश्चन्द्राननस्तथा दीप्तशक्तिः प्रशान्तात्मा भद्रकुक्कुटमोहनः षष्ठे प्रियश्च धर्मात्मा पवित्रो मातृवत्सलः कन्या भर्ता विभक्तश्च स्वाहेयो रेवतीसुतः प्रभुर्नेता विशाखश्च नैगमेयः सदुश्चरः सुव्रतो ललितश्चैव बालक्रीडनकप्रियः खचारी ब्रह्मचारी च शूरः शरवणोद्भवः विश्वामित्रप्रियश्चैव देवसेनाप्रियस्तथा वासुदेवप्रियश्चैव प्रियः प्रियकृदेव तु नामान्येतानि दिव्यानि कार्तिकेयस्य यः पठेत् स्वर्गं कीर्तिं धनं लभेन्नात्र संशयः स्तोष्यामि
चैतानि कुरु प्रवीर ब्रह्मण्यो वै ब्रह्मजो ब्रह्मविच्च ब्रह्मेशयो ब्रह्मवतां वरिष्ठः ब्रह्मप्रियो ब्राह्मणः सर्वमन्त्रित्वं ब्राह्मणानां जनेत स्वाहा स्वधा त्वं परमं पवित्रं मन्त्रस्तुतस्त्वं प्रथितः षडच्चिः संवत्सरस्त्वमृतवश्च षड्व्ययी मासार्थमासाश्च दिनं दिशश्च त्वं पुष्कराक्षस्त्वरविन्दवक्त्रः सहस्रचक्षोऽसि सहस्रबाहुः त्वं लोकपालः परमं भविश्च त्वं भावनः सर्वसुरासुराणां त्वमेव सेनाधिपतिः प्रचण्डः प्रभुर्विभुश्चाप्यथ शक्रजेत सहस्रभुस्त्वं धरणी त्वमेव सहस्रतुष्टिश्च सहस्रभुक् च सहस्रशेषस्त्वमनन्तरूपः सहस्रपात्वं दशशक्तिधारी गङ्गासुतस्त्वं स्वमतेन देव स्वाहा महे कृत्तिकानां तथैव त्वं क्रीडसे षण्मुखः कुक्कुटेन यथेष्टनानाविधकामरूपी दीक्षासि सोमो मरुतः सदैव धर्मोऽसि वायुरचलेन्द्र इन्द्रः सनातनानामपि शाश्वतस्त्वं प्रभुः प्रभूणामपि चोग्रधन्वा ऋतस्य कर्तादितिजान्तकस्त्वं जेता रिपूणां प्रवरः सुराणां सूक्ष्मं तपस्तत्परमं त्वमेव परावरज्ञोऽसि परावरस्त्वं धर्मस्य कामस्य परस्य चैव त्वत्तेजसा कृत्स्नमिदं महात्मन् व्याप्तं जगत्सर्वसुरप्रवीर शक्त्या मया संस्तुतलोकनाथ नमोऽस्तु ते द्वादशनेत्रबाहो अतः परं वेद्मि गतिं न तेऽहम् स्कन्दस्य य इदं विप्रः पठेज्जन्म समाहितः श्रावयेत् ब्राह्मणेभ्यो यः शृणुयाद्वाद्विजेरितं धनमायुर्यशो दीप्तं पुत्रान् शत्रुजयं तथा सपुष्टितुष्टि सम्प्राप्य स्कन्दसालोक्यमाप्नुयात् इति श्रीमन्महाभारते अरण्यपर्वणि त्रयस्त्रिंशदधिकद्विशततमोऽध्याये स्कन्दस्तोत्रं सम्पूर्णम्। शिवयोस्तनुजायास्तु श्रितमन्दारशाखिने शिखिवर्यतुरङ्गाय सुब्रह्मण्याय मङ्गलम्। भक्ताभीष्टप्रदायास्तु भवरोगविनाशिने राजराजादिवन्द्याय रणधीराय मङ्गलम्। शूरपद्मादिदैतेय तमिश्रकुलभानवे तारकासुरकालाय बालकायास्तु मङ्गलम्। वल्लीवदनराजीव मधुपाय महात्मने उल्लसन्म
फालनेत्रसुतः प्रभुः पिङ्गळकृत्तिकासूनुः शिखिवाहो द्विषड्भुजः द्विषण्नेत्रशक्तिधरः पिशितासप्रभञ्जनः तारकासुरसंहारी रक्षो बलविमर्दनः मत्तः प्रमत्त उन्मत्तः सुरसैन्यसुरक्षकः देवसेनापति प्राज्ञ कृपालुर्भक्तवत्सलः उमासुतशक्तिधरः कुमारः क्रौञ्चधारणः सेनानीरग्निजन्मा च विशाखः शङ्करात्मजः शिवस्वामी गणस्वामी सर्वस्वामी सनातनः अनन्तमूर्ति रक्षोभ्य पार्वती प्रियनन्दनः गङ्गासुतः शरोद्भूत आहोत पावकात्मजः जृम्भः प्रजृम्भ उज्जृम्भः कमलासनसंस्तुतः एकवर्णो द्विवर्णश्च त्रिवर्णः सुमनोहरः चतुर्वर्ण पञ्चवर्णः प्रजापतिरहस्पतिः अग्निगर्भः समीगर्भो विश्वरेतासुरारिः हरिद्वर्णः शुभकरो पटुश्च वटुवेशभृत् पूषागभस्तिर्गहनः चन्द्रवर्णकलाधरः मायाधरो महामायी कैवल्यशङ्करात्मजः विश्वयोनिरमेयात्मा तेजोनिधिरणामयः परमेष्ठी परब्रह्म वेदगर्भो विराट्सुतः पुलिन्दकन्या भर्ता च महासारस्वतावृतः आश्रितोऽखिलदाता च चोरघ्नो रोगनाशनः अनन्तमूर्तिरानन्द शिखण्डीकृतकेतनः दम्भः परमडम्भश्च महाडम्भो वृषाकपिः कारणोपात्तदेहश्च कारणातीतविग्रहः अनीश्वरो मृतप्राण प्राणायामपरायणः विरुद्धहन्ता वीरघ्नो रक्तश्यामगलोऽपि च सुब्रह्मण्यो गुहप्रीतो ब्रह्मण्यो ब्राह्मणप्रियः वंशवृद्धिकरो वेदो वेद्योक्षयफलप्रदः इति श्रीसुब्रह्मण्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतम् शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुच्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम् श्री ज्ञानशक्त्यात्मने नमः। श्री
स्कन्दाय नमः श्री अग्निगर्भाय नमः श्री बाहुलेयाय नमः श्री गाङ्गेयाय नमः श्री शरवणोद्भवाय नमः श्री कार्तिकेयाय नमः श्री कुमाराय नमः श्री षण्मुखाय नमः श्री तारकारये नमः श्री सेनान्ये नमः श्री गुहाय नमः श्री ब्रह्मचारिणे नमः श्री शिवतेजसे नमः श्री क्रौञ्चधारिणे नमः श्री शिखिवाहनाय नमः